इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। श्री गुरुभ्यो नमः। विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः इति प्रथमः श्लोकः। विश्वं विष्णुः वषट्कारः भूतभव्य भवत्प्रभुः भूतकृत् भूतभृत् भावः भूतात्मा भूतभावनः इत्येवं पदच्छेदः। तत्र विश्वम् इति आद्यं नाम विश्वशब्दः सर्वशब्दपर्यायः एवञ्च विश्वम् इत्यस्य सर्वम् इत्यर्थो भवति, जगदिति च अर्थो भवति। सर्वम् इत्यर्थः यदा स्वीक्रियते तदा सर्वस्यापि अस्य कारणं भवति परमात्मा इति कृत्वा कार्यकारणयोः तादात्म्यम् आलोच्य ब्रह्मैव विश्वम् इति शब्देन कीर्त्यते इति वक्तव्यम्। ब्रह्मैवेदं विश्वम् इति श्रुतिरस्ति। विशिष्य वेदान्तशास्त्ररीत्या सर्वोऽप्ययं प्रपञ्चः परमात्मनि तादात्म्येन आरोपितः इति वर्तते। आरोपितत्वादेव प्रपञ्चस्य स्वतन्त्रसत्ता नास्ति। तथा च परमात्मापेक्षया प्रपञ्चस्य अनन्यत्वं वेदान्तशास्त्रे समर्थितं वर्तते। तस्मात् सर्वस्यापि वाचकः यः शब्दः सर्वशब्दः अथवा विश्वशब्दः तेनापि शब्देन ब्रह्मैव कीर्त्यते। अथवा विश्वरूपः परमात्मा विश्वम् इत्युच्यते। विश्वम् इदं समस्तं जगत् परमात्मनः उपासनार्थम् उपाधित्वेन स्वीक्रियते। अस्माभिः उपासनोपाधित्वेन स्वीक्रियते, ध्यानोपाधित्वेन स्वीक्रियते इति कृत्वा प्रपञ्चवाचकेन शब्देनापि उपचारपूर्वकं ब्रह्मैव स्तोतुं शक्यते इति कृत्वा विश्वम् इत्युक्तम्। अथवा सृष्टिकाले मायया सकलं जगत् सृष्ट्वा तस्मिन् जीवरूपेण विशति इति विश्वम्। परमात्मा जीवभावेन प्रपञ्चेऽस्मिन् विशति प्रविशति इति कृत्वा विश्वम् इत्युच्यते। अथवा प्रलयकाले सर्वमिदं जगत् परमात्मनि विशति परमात्मनि प्रविशति इति कृत्वा विशत्यस्मिन् जगदिति विश्वम् विश्वशब्देन परमात्मा उच्यते। एवम् अनेकैः प्रकारैः विश्वशब्दस्य व्याख्यानं कर्तुं शक्यते। विश्वस्मै नमः इत्येवं प्रयोक्तव्यं। यदा विश्वशब्दः सर्वशब्दपर्यायः भवति, यद्यपि भगवतः संज्ञा इति पक्षे विश्वाय इति प्रयोक्तव्यमासीत्, तथापि न इयं रूढा संज्ञा अपि तु अवयवार्थप्रधाना संज्ञा इति कृत्वा तम् अवयवार्थं पुरस्कृत्य विश्वस्मै इत्येव प्रयोगः कर्तुं शक्यते इति वदन्ति। अयमेव विश्वशब्दः यदि जगदित्यर्थे जगत्पर्यायतया स्वीक्रियते तर्हि विश्वाय नमः इत्यपि प्रयोगः साधुरेव इत्यपि मन्तव्यम्। विश्वं विष्णुः विष्णुः इति द्वितीयं नाम। वेवेष्टि इति विष्णुः व्याप्नोति इत्यर्थः। विषुलव्याप्तौ इति धातुः। विषुलव्याप्तौ इति धातोः नु प्रत्ययः। पूर्वं विश्वम् इत्यत्र विषप्रवेशने इति धातोः क्वन् प्रत्ययः, कर्तरि क्वन् प्रत्ययः अथवा अधिकरणे क्वन् प्रत्ययः। प्रपञ्चः अस्मिन् प्रविशति इति अधिकरणे क्वन् प्रत्ययः। अत्र तु विषुलव्याप्तौ इति धातोः नु प्रत्ययः विष्णुः इति रूपं सिद्ध्यति। सर्वं व्याप्नोति, सर्वव्यापकः इत्यर्थः अस्य शब्दस्य लभ्यते। विष्णवे नमः
इति चतुर्थ्यन्तं प्रयोक्तव्यम्। ततः परं वषट्कारः इति तृतीयं नाम। वषट् क्रियते अस्मै इति वषट्कारः। वषट् क्रियते इत्यस्य अर्थः कः इति चेत् यज्ञेषु देवतानां कृते हविः प्रदानकाले वौषट् इत्येवं प्रयोगः क्रियते। वौषडन्ताः यागाः इत्युच्यते। यागकाले वौषट् इत्येवं शब्दोच्चारणं भवति। तर्हि इदमेव वषट्कारः इति शब्देन स्वीकर्तव्यम्। वषट् क्रियते अस्मै इति वषट्कारः। एवञ्च यस्यै देवतायै वषट् क्रियते, वषट् इत्युक्त्वा द्रव्यं हविः त्यज्यते, सा देवता एव वषट्कारः इति शब्देन वक्तव्या। भगवान् नारायणस्तु सर्वदेवतामयः इति कृत्वा भगवान् अपि वषट्कारः इति शब्देन अत्र स्तूयते इति अवगन्तव्यम्। अथवा वषट् क्रियते अस्मिन् इति वषट्कारः। एवं यदा विग्रहः स्वीक्रियते तर्हि वषट्कारशब्दस्य यज्ञः इत्यर्थो भवति। यज्ञे खलु वषट् क्रियते, तस्मात् वषट्कारशब्दस्य यज्ञः इत्यर्थः। यज्ञो वै विष्णुः इति तैत्तिरीयसंहितायां वर्तते। तस्मात् यज्ञरूपत्वेन रूपेण भगवान् अत्र स्तूयते इति अस्माभिः वक्तुं शक्यते। वषडित्यव्ययं भवति, हविर्दानार्थकम् अव्ययं भवति। तत्र कृधातोः गजन्तरूपं कार इति योजयित्वा वषट्कारः इति शब्दः निष्पादितो वर्तते। ततः परं भूतभव्यभवत्प्रभुः इति नाम। भूतञ्च भव्यञ्च भवच्च भूतभव्यभवन्ति तेषां प्रभुः भूतभव्यभवत्प्रभुः इति विग्रहः। भूतं नाम अतीतम् इत्यर्थः। भव्यं नाम आगामि यत् भविष्यति तद्भव्यं। भवदित्युक्ते इदानीं विद्यमानं भवत्। एवञ्च गतस्य आगमिष्यतः इदानीं विद्यमानस्य च सर्वस्यापि अयं प्रभुः भगवान् अथवा भूतभव्यभवत्प्रभुः इति उच्यते। भूसत्तायाम् इति धातोः कतप्रत्यये भूतकालार्थककतप्रत्यये भूतम् इति शब्दः, यत्प्रत्यये भव्यम् इति शब्दः, स च भविष्यदर्थकः। एवं वर्तमानार्थकः शत्रुप्रत्ययः यदा योज्यते तदानीं भवत् इति रूपम्। एवञ्च भूतञ्च भव्यञ्च भवच्च भूतभव्यभवन्ति तेषां प्रभुः भूतभव्यभवत्प्रभुः। प्रभुः नियन्ता इत्यर्थः। प्रकर्षेण भवति इति प्रभुः। नियन्ता इत्यर्थः। भगवान् सर्वनियन्ता इति कृत्वा भूतभव्यभवत्प्रभुः इति कीर्त्यते। एतदनन्तरं भूतकृत् इति नाम। भवन्तीति भूतानि। भूधातोः कर्तरि कतप्रत्ययः। भूतानि प्राणिनः जीवाः इत्यर्थः। भूतानि करोति इति भूतकृत्, अथवा भूतानि कृन्दति नाशयति इत्यर्थः। भूतानि कृन्दति इति वा प्रलयकाले सर्वाणि भूतानि नाशयति, सर्वं संहरति इत्यर्थे वा भूतकृत् इति शब्दः निष्पादयितुं शक्यते। भूतानि कृणोति इति वा भूतकृत् इति शब्दः लभ्यते। एवञ्च भूतानि करोति, भूतानि कृन्दति, भूतानि कृणोति इति वा भूतकृत्। कृधातोः क्विप् प्रत्ययः। ततः परं भूतभृत्। अत्रापि भूतशब्दः पूर्वमेव उक्तः। भूतानि बिभर्ति इति भूतभृत्। बिभर्ति इत्यस्य पालयति पोषयति इत्यर्थः। भरणं करोति पालयति। भूतभृत् भूतानि बिभर्ति इति भूतभृत्। दुभृन्य भो धारणपोषणयोः इति धातुः। धारणम् अथवा पोषणम् इत्यर्थे भृन्य धातुः अस्ति। तस्य धातोः इदं रूपं पिबन्तरूपं भूतभृत् इति। भूतकृत् भूतकृते नमः, भूतभृत् भूतभृते नमः, एवं चतुर्थ्यन्तप्रयोगः कर्तव्यः। पूर्वं भूतभव्यभवत्प्रभुः इत्यत्रापि
भूतभव्यभवत्प्रभवे नमः इति चतुर्थ्यन्तप्रयोगः कर्तव्यः। ततः परं भावः इति भूतकृत् भूतभृत् भावः भवतीति भावः कर्तरि न प्रत्ययः भूधातोः प्रपञ्चरूपेण भवति अथवा भावे घञ् प्रत्ययः भवनं भावः भावाय नमः इति प्रयोगः कर्तव्यः। ततः नामद्वयम् अवशिष्यते भूतात्मा भूतभावनः भूतानाम् आत्मा भूतात्मा आत्मा इत्यनेन अन्तर्यामी इत्यर्थो विवक्षितः। एवञ्च सर्वेषां भूतानां जीवानाम् अन्तर्यामी भगवान् भूतात्मा इत्युच्यते। अत सातत्यगमने इति धातोः मनिन् प्रत्यये आत्मा इति शब्दः निष्पद्यते। कर्तरि मनिन् प्रत्ययः सर्वव्याप्तः सर्वत्र प्रविष्टः इत्याद्यर्थः आत्मशब्दस्य वस्तुगत्या भवति। स्वरूपम् इत्यर्थेपि आत्मशब्दः प्रयुज्यते। भूतानाम् आत्मा भूतात्मा भूतात्मने नमः इति प्रयोक्तव्यम्। ततः परम् अन्तिमं नाम भूतभावनः भूतानां भावनः भूतभावनः भावयति इति भावनः भावयति इत्यस्य जनयति इति वा वर्धयति इति वा अर्थः स्वीकर्तुं शक्यते। एवञ्च भूतानां कर्मफलं भावयति कर्मफलं जनयति अयं भगवान् इति कृत्वा भूतभावनः भूतानि भावयति इति वा भूतभावनः। भावन इत्यत्र भूधातोः निजन्तरूपं सम्पाद्य ततः ल्युट् प्रत्यये कृते भावनः इति शब्दो लभ्यते। ल्युट् इत्यत्र अन आदेशो भवति। एवञ्च भूतभावनः इति रूपं सिद्ध्यति। कर्तरि ल्युट् अयं भवति अकारान्तशब्दः भवति। तथा च भूतभावनाय नमः इति प्रयोक्तव्यं भवति। इत्थम् आद्येन श्लोकेन 9 नामानि सङ्गृहीतानि वर्तन्ते।